स्वाहाचमन्योकं सदा ॐ यथास्थाने तद्विभागनैवेद्यकं स्वाहा नैवेद्यन्ते स्वाहाचमन्योकं सदा ताम्बूलं पलाशकं परिपूजयामि निर्घात्याचमन्योकं सदा ॐ लक्ष्मीपरि ध्यानं पुष्पाञ्जलि गृहीत्वा ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय भूषिताय गौरीश्वराय नमो नमस्ते। ॐ आयुर्देहि वसुदेहि श्रीदेहि शङ्कर पद्मजनन्दनन्दन ॐ स्थानेश्वरि नमस्तुभ्य रूपसौख्यप्रदायिनि स्थानकाम प्रतिदेवी सदा मङ्गलकारिणि गणपति द्वाविंशदेवताभ्यो मन्त्रपुष्पाञ्जलि समर्पयामि। प्रार्थनापूर्वकं नमस्करोमि। नमो नमस्ते। हे पूर्णसा पूर्णसङ्काशा पूर्णशैव मनोरथा पूर्णकुम्भप्रसादेन पूजा मे पूर्णतां व्रजे। ॐ भोलानन्द बाबा हरि बोल।